अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। अयि मान्यमान्याः सादरं वन्दनानि। षोडशे दिनाङ्के बेङ्गळूरुनगरे भारतीय संत महापरिषदः लोकार्पण महोत्सवः समायोजयिष्यमाणः वर्तते। या च परिषत् भारतीय संस्कृतेः भारतराष्ट्रस्य च सुदृढं परिरक्षणेच्छया समुद्घाट्यमाना वर्तते। तस्मिंश्च लोकार्पण महोत्सवे महता आनंदेन सोत्साहेन सेवायै दासजनोऽहं भागं ग्रहीतुकामः समागच्छन् वर्ते। तदत्र अनेके स्वामिनः साधवः महान्तः मंडलेश्वराः महामंडलेश्वराः पीठाधिपतयः एवं अन्ये च जीयर स्वामिनः भट्टाचार्याः बहवः पदाधिकारिणः भागं गृहीतुं सोत्साहमागच्छन्तो वर्तन्ते। येषाञ्च सर्वेषाम् आशीर्भिः अनुगृहीतो भवितुं दासजनोऽहम् आनन्देन समागच्छन् वर्ते इति निवेदये। श्रीमते रामानुजाय नमः। जय श्रीमन्नारायण।